शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। इदानीं वयं गीतायाः अष्टादशाध्यायं पठामः। अष्टादशाध्याये द्वात्रिंशत्तमश्लोकः पठितः। अत्र बुद्धेः विषयमधिकृत्य बुद्धौ अपि बुद्धिः अपि त्रिविधा भवति इति। ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः इति श्रीकृष्णेन उक्तं खलु। ज्ञानं त्रिविधं भवति। ज्ञानम् इत्युक्ते सात्विकज्ञानं राजसज्ञानं तामसज्ञानम् इति। सात्विकं ज्ञानम् इत्युक्ते सात्विकं ज्ञानं कथं पश्यति। ज्ञानं नाम उदाहरणतया सत्यं ज्ञानमनन्तं ब्रह्म इति ज्ञानं वर्तते। तेन ज्ञानेन मनुष्यः कथं पश्यति। यदि तत् ज्ञानम् अस्माकं बुद्धौ स्थापितं भवति तदानीं कथम् अस्माकं दृष्टिः भवति। अस्माकं दृष्टिः अपि सर्वत्र ब्रह्मदृष्टिरेव भवति। अतः सात्विकज्ञानी किं करोति। कथं वर्तते इत्युक्ते सर्वत्र ब्रह्म पश्यति। अविभक्तं विभक्तेषु पश्यति। यद्यपि पुरतः अनेके जनाः सन्ति, अनेके विषयाः सन्ति, सर्वत्र एकत्वं पश्यति। एकत्वदर्शनं सात्विकं ज्ञानं, भिन्नत्वदर्शनं राजसं ज्ञानम्। एवमेव किमपि अल्पं विषयं स्वीकृत्य तदेव कृत्स्नं तदेव सर्वम् इति यः कश्चित् वदति, तदेव सर्वैः अङ्गीकर्तव्यम् इति यदा वदति तत् तामसं ज्ञानमिति। एवमेव ज्ञानं कर्म च। कर्म अपि तामसं कर्म, सात्विकं कर्म अन्यत्, राजसं कर्म अन्यविधं भवति, तामसं कर्म अन्यविधं भवति। एवमेव कर्ता कर्ता अपि त्रिविधः भवति गुणभेदतः। एवमेव बुद्धेर्भेदं धृतेश्चैव इति गतकक्षायां वयं पठितवन्तः। बुद्धेर्भेदं, बुद्धिः इत्युक्ते अर्थः कः। बुद्धिः इत्युक्ते निश्चयात्मिका बुद्धिः खलु। निश्चयात्मिका बुद्धिः। अस्माकं बुद्धिः कथं कार्यं करोति। ज्ञानम् आश्रित्य एव कार्यं करोति। ज्ञानं यथा भवति तत् अनुसृत्य एव अस्माकं बुद्धिरपि प्रवर्तते। यदि सम्यक् ज्ञानं वर्तते चेत् बुद्धिः अपि समीचीनमार्गेण गच्छति। बुद्धिः अपि सम्यक् निश्चयं करोति। यदि ज्ञानं रागद्वेषादियुक्तं भवति, अस्माकं ज्ञाने सम्यक् ज्ञानं नास्ति, रागद्वेषादियुक्तं ज्ञानं वर्तते, तदानीं कर्ता अपि एवमेव वर्तते, बुद्धिः अपि एवमेव गच्छति। बुद्धिः अपि तत्र किं स्वार्थबुद्धिः वर्तते, स्वलाभाय कार्यं करोति इत्येवं तस्य बुद्धिः भवति। तामसी बुद्धिः अपि एवमेव भवति खलु। तामसी बुद्धौ तामसबुद्धौ किं भवति। अधर्ममेव धर्ममिति स्वीकरोति। अधर्मं धर्ममिति या बुद्धिः स्वीकरोति, या बुद्धिः मन्यते, सर्वान् विषयान् विपरीतरूपेण मन्यते, सा बुद्धिः किं तामसी इति सा बुद्धिः उक्ता। इदानीं सात्विकी धृतिः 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 इति शब्दस्य अर्थः कः। बुद्धिः इत्युक्ते निश्चयात्मिका बुद्धिः। एकं निर्णयं स्वीकृतम् इति चिन्तयतु। कश्चित् निर्णयः स्वीकृतः। निर्णयः निर्णयमिति न निर्णयः अथवा निश्चयः। कश्चन निर्णयः स्वीकृतः। तदनन्तरं किं करणीयं। तस्य तं निश्चयम् अथवा निर्णयं कार्यरूपेण आनेतव्यं खलु। कार्यरूपेण आनेतव्यं चेत् अस्माकम् उत्साहः, धृतिः इत्युक्ते डिटर्मिनेशन्, एवमेव एन्तूसियासम् इत्यादि उत्साहशक्तिः अपेक्षिता खलु। अत्र बुद्धिः इत्युक्ते ज्ञानशक्तिः, धृतिः इत्युक्ते क्रियाशक्तिः इति मधुसूदनसरस्वत्याः व्याख्यायां वयं दृष्टवन्तः। मधुसूदनसरस्वती किं वदति इत्युक्ते बुद्धेर्भेदं धृतेश्चैव इत्यस्य श्लोकस्य व्याख्यायां बुद्धिः इत्युक्ते ज्ञानशक्तिः। ज्ञानं
कस्मिन् मार्गे प्रवर्तते इति कथं निश्चयं करोति इति एवम् अथवा अतः ज्ञानशक्तिः इति उक्तवन्तः। अत्र क्रियाशक्तिः कर्म करणसमये अस्माकम् उत्साहः कीदृशः भवति, अस्माकं डिटर्मिनेशन् कीदृशं भवति, विल् पवर् कीदृशं भवति इत्येवम् अत्र धृतिः इति। सात्विकी धृतिः कीदृशी कथं भवति इति इदानीं द्रष्टव्यम्। अग्रिमश्लोके इत्युक्ते त्रयस्त्रिंशत्तमश्लोके 33 श्लोके धृत्या यया धारयते इत्यस्मिन् श्लोके अस्माभिः इदानीं द्रष्टव्यम्। श्रीनिवास कृपया पठतु। तथैव आचार्य। एकत्रिंशत्तमः श्लोकः। 30 धृत्या यया ओके ओके एक ओके ओके 30तमश्लोकः अस्माभिः पठितः खलु। प्रवृत्तिञ्च निवृत्तिञ्च कार्याकार्ये भयाभये बुद्धिः सा पार्थ सात्विकी एतावत्पर्यन्तं पठितं खलु। इदानीं 31तमश्लोकः पठनीयः। बुद्धिः कथं भवति, राजसी बुद्धिः सात्विकी बुद्धिः कथं भवति इति अस्माभिः पूर्वं दृष्टम्। इदानीं राजसी बुद्धिः कथं भवति, तामसी बुद्धिः कथं भवति इति इदानीम् अस्माभिः द्रष्टव्यम्। 31तमश्लोकः पठनीयः। कृपया पठतु। यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी। यया धर्मम् अधर्मं च धर्मम् अधर्मम् इति एकवचने द्वितीय एकवचन शब्दाः सर्वे अपि कार्यं च अकार्यं च इति धर्मम् अधर्मं च कार्यं च अकार्यम् एव च अयथावत् प्रजानाति सा बुद्धिः हे पार्थ राजसी इति पदविभागः। यत्र यया बुद्ध्या यया बुद्ध्या इति शब्दः नास्ति, वयं वक्तुं शक्नुमः यया बुद्ध्या मनुष्यः अथवा मनुष्यः एव अयं साधकः न खलु। साधकः अस्ति चेत् सात्विकी बुद्धिः भवति, साधकः नास्ति। अयं जनः व्यावहारिकः जनः, लोकव्यवहारे सक्तः जनः। धर्मं च अधर्म यया बुद्ध्या धर्मं च अधर्मं च कार्यं च अकार्यमेव च अयथावत् अयथार्थरूपेण प्रजानाति सा बुद्धिः हे पार्थ राजसी इत्यत्र सुलभाः शब्दाः एव। यया धर्मं धर्मशब्दस्य अर्थः कः? धर्मः इत्युक्ते शास्त्रेषु विहितः, शास्त्रेषु विहितं निषिद्धमिति, विहितकर्म निषिद्धं कर्म इति वर्तते। एवमेव शास्त्रं किं करोति, शंसति इति शास्त्रमपि, शास्ति इति शास्त्रं शंसति इति शास्त्रम्, अर्थात् एवं करोति चेत् सम्यक् भवति इति शंसति अपि प्रशंसति अपि। अत्र शंसति इत्युक्ते वेदान्तशास्त्रे प्रवर्तन् उदाहरणतया श्रवणमनन निदिध्यासनादीनि करणीयानि, अत्र विधिः नास्ति, शंसति एव तस्मिन् सन्दर्भे शंसति। शास्ति इत्युक्ते एवं करणीयं, चौर्यं न करणीयं, किमपि अन्यत् दुष्कर्म न करणीयम् इति यदा वदति तत् निषिद्धं कर्म। एवम् अवश्यं करणीयं, सन्ध्यावन्दनादि करणीयम् इत्युक्ते विहितं कर्म। परन्तु वेदान्त अध्ययने वा तत्र विधिः न भवति, केवलं शंसनं भवति। शंसनम् इत्युक्ते प्रशंसनं भवति। एवं धर्मं च अधर्मं च, शास्त्रेषु यो विहितः स धर्मः, शास्त्रेषु यो निषिद्धः सः अधर्मः इति। अत्र किं राजसी बुद्धिः खलु। अत्र शास्त्रविधिं विहाय शास्त्रं प्रायः पठितवान् अस्ति, तथापि रागद्वेषवशात् राजसः पुरुषः इत्युक्ते कथं, राजसः इत्युक्ते रजोगुणवान्, रजः इत्युक्ते रजो रागात्मकं विद्धि, रागात्मकम् अत्र रागद्वेषौ स्तः। एवमेव ईर्ष्या असूया इत्यादीनि सर्वाण्यपि तत्र भवन्ति। एवं भवति चेत् सः कथं निर्णयं स्वीकर्तुं शक्नोति, सम्यक् निर्णयं कथं स्वीकर्तुं शक्नोति। यदि बुद्धौ रागद्वेषादयः न भवन्ति तदानीमेव सः इम्पार्शियल् रूपेण निष्पक्षपात इति तेलुगु भाषायां वदामः, संस्कृते अपि वक्तुं शक्नुमः। पक्षपातः इत्युक्ते कः अर्थः, पक्षे पतति इति पक्षपाती इति खलु। पक्षपातः निष्पक्षपातबुद्ध्या यदि वयं निर्णयं स्वीकुर्मः चेत्
सा बुद्धिः सात्विकी बुद्धिः इति। परन्तु अत्र निष्पक्षपातरूपेण निर्णयं स्वीकर्तुं न शक्नोति रागद्वेषवशात्। अत एव अयं जनः अयथावत् तत्र विषयः वस्तु तत्त्वम् एकरीत्या वर्तते, परन्तु असमीचीनं निर्णयं स्वीकरोति इति। एवं भवति। अधर्मञ्च स्वबुद्ध्या एव रागद्वेषवशात् अथवा अहमेव सर्वं जानामि, किमर्थं धर्मः पालनीयः, किमर्थं नियमाः पालनीयः। यथा जनाः कार्यालयेषु गच्छन्ति, वयं कार्यालयेषु पश्यामः, एवं विधान् जनान् वयं कार्यालयेषु अपि पश्यामः। एते नियमाः सर्वे अपि साधारणजनानां कृते अस्माभिः नियमाः उल्लङ्घनीयाः भवन्ति। यदि नियमाः उल्लङ्घिताः भवन्ति चेदेव वयं किमपि कार्यं कर्तुं शक्नुमः इत्यपि तत्र कश्चित् वादः वर्तते। एवं जनाः अपि वर्तन्ते। तत्र एवं नियमाः सर्वेपि सामान्यजनानां कृते इत्यपि कश्चन वादः वर्तते। तत् त्यजतु। परन्तु अत्र कार्यं च अकार्यमेव च। कार्यम् इत्युक्ते शास्त्राणि वदन्ति खलु, किं तव वर्णः एवमस्ति, तव आश्रमः एवमस्ति, वर्ण आश्रम अनुसारेण त्वया त्वं ब्राह्मणः अथवा त्वं क्षत्रियः इति वा। इदानीं तु क्षत्रियाः इत्यादयः न सन्ति, परन्तु ब्राह्मणाः इति केचन सन्ति। इदानीं केचन सन्ति। अर्थात् ब्राह्मणाः इत्युक्ते अन्येषां जनानां किं जातम् इत्युक्ते क्षत्रियाः, वैश्याः, शूद्राः इति पूर्वस्मिन् काले गुणकर्मविभागशः इति यथा श्रीकृष्णेन उक्तं, गुणानां वशात् कर्मविभजनमासीत्। परन्तु इदानीं तु सर्वमपि समाजे परिवर्तनं जातम् इति कारणात् तत्सर्वमपि लुप्तं जातम्। परन्तु ब्राह्मणाः इति केचन जनाः इदानीमपि सन्ति। ब्राह्मणाः इति केचन जनाः इदानीमपि शास्त्राणि अध्ययन्ति, शास्त्राणाम् अध्ययनं कुर्वन्ति। एवमेव वेदानां रक्षणं कुर्वन्ति। वेदानां रक्षणम् इत्यादिकं सर्वं अनेके जनाः कुर्वन्ति खलु। समीचीनमार्गे एव तिष्ठन्ति। अन्येषाम् अपेक्षया समीचीनमार्गेण, उत्तममार्गेण एव स्थिताः भवन्ति। अतः ये जनाः, केचन जनाः ब्राह्मणाः एतावत्पर्यन्तं सन्ति इति कारणादेव अस्माकं धर्मः इदानीं सम्यक् समीचीनरूपेण वर्तते इदानीमपि। यद्यपि बहवः तत्र त्रुटयः सन्ति, तदानीमपि किञ्चित् धर्मः वर्तते एव। शनैः शनैः एकपादेन वा कथं वा गच्छति एव। एवम् अत्र कार्यम् इत्युक्ते वर्णाश्रमानुसारेण अथवा देशकालानुरूपेण अपि। यस्मिन् देशे काले च निमित्ते च यः धर्मो भवति इति शङ्कराचार्याणां वाक्यमपि वर्तते। यस्मिन् देशे निमित्ते कार्ये च, यस्मिन् काले देशे काले निमित्ते च यत् यो धर्मः भवति स एव देशान्तरे कालान्तरे वा निमित्तान्तरे वा अधर्म इति व्यवह्रियते इति तेषां वाक्यम् एकत्र वर्तते। अतः देशकालानुसारेण अपि धर्मः ज्ञातव्यः। ज्ञात्वा अयं जनः कार्यं करोति। एवमेव कार्यञ्च अकार्यमेव च अयथावत्। यथावत् इत्युक्ते यथा वस्तुरूपं वर्तते, वस्तुतत्त्वं वर्तते, तथा ज्ञानं वर्तते चेत् यथावत् जानाति इति। अयथावत् इत्युक्ते वस्तुतत्त्वम् एकरूपेण वर्तते, अयम् अन्यरूपेण जानाति। बुद्धिहीनः इति न, स्वबुद्धिम् उपयुज्य एव रागद्वेषवशात् नियमानाम् उल्लङ्घनं करोति। अहङ्कारवशात् वा गर्ववशात् वा नियमानाम् उल्लङ्घनं करोति रागद्वेषवशात्। एवं कस्मैचित् लाभं करोति, कस्मैचित् हानिं करोति इत्येवं तस्य कार्याणि भवन्ति। अयथावत् प्रजानाति बुद्धिः सा पार्थ राजसी। सा बुद्धिः राजसी बुद्धिः भवति। सात्विकी बुद्धिः कथं आसीत्? बन्धं मोक्षं च या वेत्ति इति। यस्मिन् कर्मणि बन्धः वर्तते, यस्मिन् कर्मणि तत्र केन कारणेन, केन कर्मणा अहं बन्धात् विमुक्तो भविष्यामि इत्येवं सः तत्र विचारं करोति।
परन्तु अत्र तादृशः विचारः नास्ति। अत एव राजसी बुद्धिः भवति, बन्धमोक्षविषये तस्य चिन्ता न भवति, तस्य चिन्तनं न भवति इति। सा बुद्धिः सा पार्थ सा राजसी इति। अनन्तरश्लोकं पठतु श्रीनिवास। तथैव आचार्य। अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। राजसः जनः किं करोति? यत्किञ्चित् शास्त्रं ज्ञात्वा अपि तस्य उल्लङ्घनं करोति। अयं जनः अपि शास्त्रं न जानाति इति न वक्तुं शक्नुमः। परन्तु धर्मः एकरूपेण वर्तते, परन्तु स्वेच्छया अधर्मं स्वीकरोति, स्वेच्छया अधर्मम् अङ्गीकरोति। अधर्मं धर्मम् इति या मन्यते तमसा आवृत अथवा वृता इत्यपि वक्तुं शक्नुमः। आवृत वृत एक एव। सर्वार्थान् विपरीतान् च बुद्धिः सा पार्थ तामसी। हे पार्थ, तामसी बुद्धिः एवं भवति। तामसी बुद्धिः कथं भवति? या बुद्धिः अधर्मं धर्ममिति मन्यते, कस्मात् कारणात् इत्युक्ते तमसा वृता सती या बुद्धिः अधर्ममेव धर्ममिति मन्यते, तमोगुणवशात् इति। अनन्तरं च सर्वार्थान् विपरीतान्, सर्वान् पदार्थान्, सर्वान् ज्ञेयपदार्थान् विपरीतरूपेण जानाति, नियमानाम् उल्लङ्घनं सन्तोषेण करोति इत्यपि। इत्येवं सर्वार्थान् विपरीतांश्च सा बुद्धिः, अर्थात् विपरीतबुद्धिः, विनाशकाले विपरीतबुद्धिः इत्यपि वर्तते खलु। एवं सा बुद्धिः हे पार्थ तामसी। केचन जनाः स्वबुद्ध्या इत्युक्ते वालण्टरिलि इति ज्ञात्वा अपि कर्माणि कुर्वन्ति। केचन जनाः तमोगुणे अपि, उदाहरणतया रावणः वर्तते। रावणः शास्त्राणि सर्वाणि जानाति, परन्तु तस्य मदः वर्तते। मदः इति तमोगुणस्य चिह्नं। मदः इत्यपि तमोगुणस्य चिह्नं। न केवलं बुद्धिहीनता अपि तु मदः अपि। धनमदः भवेत्, यौवनमदः भवेत्। यौवनं धनसम्पत्तिः, प्रभुत्वम्, अविवेकिता, एकैकमप्यनर्थाय इति उक्तं खलु। तानि सर्वाण्यपि तत्र यौवनं किं तामसमिति न वक्तुं शक्नुमः, परन्तु धनसम्पत्तिः, धनमदः वर्तते, धनमदः वर्तते। यौवनं धनसम्पत्तिः, प्रभुत्वं तत्र प्रभुत्वमपि, प्रभुत्वम् इत्युक्ते अधिकारः। कस्मिंश्चित् राजपदव्यां वर्तते, तत्र अधिकारः वर्तते चेत् अहं किमपि कर्तुं शक्नोमि इति तत्र बुद्धिः भवति। एवमेव अविवेकिता। अत्र मदः, धनमदः वा अधिकारमदः वा इति भवति। अतः तमसा आवृत, मदेन मत्तः इति वदामः। एवम् अधर्मं धर्ममिति केवलम् इन्द्रियाणां प्रीणनार्थं, यथा रावणासुरः वर्तते, इन्द्रियाणां प्रीणनमेव करोति। एवमेव तत्र रामसुखदास महाशयस्य व्याख्यायां केचन उत्तमाः विषयाः सन्ति। तत्र ईश्वरनिन्दां करोति, एवमेव शास्त्रनिन्दां करोति, सत्पुरुषाणां निन्दां करोति इत्यादि गुणाः तैः वर्णितमस्ति। तत्र शास्त्र अयं तमोगुणेन व्याप्तः जनः किं करोति? तस्य बुद्धिः कथं भवति इत्युक्ते ईश्वरस्य निन्दा, शास्त्रनिन्दा, उत्तमजनानां निन्दां करोति। निषिद्धकर्मण कुर्वन्नपि गर्वम् अनुभवति। निषिद्धं कर्म कुर्वन् सः किं लज्जां न अनुभवति, अपि तु गर्वम् अनुभवति। एवमेव मन्यते तमसा आवृत, तमोगुणेन आवृत धर्मग्रन्थाः स्वार्थपरैः लिखिताः अथवा स्वार्थपरैः ब्राह्मणैः लिखिताः, निर्मिताः अथवा बलहीनैः निर्मिताः इति। मोरालिटी इस् ओन्ली फॉर द वीक इति कश्चन फिलासफर् उक्तवान्। फ्रेडरिक् नीशे इति इति जर्मन् फिलासफर् कश्चन वर्तते, फ्रेडरिक् नीशे इति।
तेन उक्तं मोरालिटी इस् द प्रोडक्ट् ऑफ द वीक इति। अस्माकं ग्रन्थेषु अपि कदा कदा दुष्टजनानां प्रवर्तनस्य वर्णन समये एतादृशाः विषयाः सन्ति। दुष्टाः जनाः कथं चिन्तयन्ति, ओ एतत् नियमाः सर्वेपि भीरूणां कृते वा बलहीनानां कृते वा निर्मिताः इत्यपि वदन्ति। इदानीन्तनकाले वयं पाश्चात्यदेशेषु अपि पश्यामः। देशेषु स्वेच्छया ते लिङ्गपरिवर्तनं कुर्वन्ति। लिङ्गपरिवर्तनम् इत्युक्ते कश्चित् बालकः डाक्टर् समीपं गत्वा वैद्यकसमीपं गत्वा अहं मम स्वेच्छा वर्तते, अहं बालिका रूपेण अहं भवितुमिच्छामि इति सः गच्छति। सः बालकः बालिका भवति, बालिका बालकः भवति। एवमेव बहवः विषयाः एवं सन्ति पाश्चात्यदेशे। ते जनाः देशेषु ते जनाः किं चिन्तयन्ति इत्युक्ते एतत् सर्वमपि अस्माकं स्वेच्छा इति ते चिन्तयन्ति। इण्डिविजुवलिसम् इति आङ्ग्लभाषायां वदन्ति। इण्डिविजुवलिसम् इति स्वेच्छा विशृङ्खलत्वम् इति। एकस्मिन् समये विशृङ्खलत्वम् इत्युक्ते दुष्प्रवर्तनम् इति चिन्तितमासीत्। इदानीं दुष्प्रवर्तनमेव अत्यन्तं फेशन् अस्ति, अत्यन्तं वेल्यू, मॉडर्न वैल्यूस् इति वदन्ति, मॉडर्न वैल्यूस् इति। एवम् अस्माकं वैल्यू परिवर्तनं जातम्। वैल्यूस् इत्युक्ते मूल्यानाम्, अस्माकं मूल्यानां वैल्यू इति शब्दस्य संस्कृते किं वक्तुं शक्नुमः? अस्माकं मूल्यानाम्, अस्माकं मान्यतानां परिवर्तनं जातम्। एकस्मिन् काले यत् पातिव्रत्यमिति उत्तमम् इति निश्चितमासीत्, इदानीन्तनकाले तु विशृङ्खलविहारः वर्तते चेत् ओ नारीणां स्वेच्छा इति इदानीं वदामः, नारी स्वेच्छा इति वदामः। एवं विशृङ्खलत्वमेव इदानीं फेशन्, इदानीं नूतनः किं नियमः इति न, आचारः जातः, नूतनः आचारः जातः। एवमस्ति। सर्वार्थान् विपरीतांश्च बुद्धिः सा पार्थ तामसी। ता बुद्धिः अस्माकं नैतिक मूल्यानां पतनमेव उन्नतिः इति चिन्तयामः। इदानीं नैतिकपतनमेव उन्नतिः इति अथवा आधुनिकता इत्यपि वयं सर्वमपि चिन्तयामः। एवम् इदानीं बुद्धिः बुद्धेः त्रैविध्यम् इदानीं दृष्टम्। इदानीं धृतिः नाम का इति द्रष्टव्यम्। धृतिः शब्दस्य अर्थः कः? क्रियाशक्तिः इति यथा मया उक्तमासीत्, मधुसूदनसरस्वती व्याख्यायां वर्तते। धृतिः ध्रियते इति धृतिः खलु, धारणाशक्तिः इति। निश्चयस्य अथवा निर्णयस्य स्वीकरणानन्तरं कार्यरूपेण कथम् आनेतव्यमिति। मनसि अपि शरीरं कार्यं करोति, स्थूलशरीरं, परन्तु मनसि एव तत् विल् पवर् अपेक्षितं खलु। तस्मिन् विषये इदानीं द्रष्टव्यम्। 33तमः श्लोकः। श्रीनिवास कृपया पठतु। तथैव आचार्य। धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थ सात्विकी। धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः इति एक एव समासः। मनश्च प्राणञ्च इन्द्रियाणि च, मनः प्राणेन्द्रियाणि इति। मनः नपुंसकलिङ्गः, लिङ्गशब्दः मनः, प्राणः पुंलिङ्गशब्दः। मनश्च प्राणश्च इन्द्रियाणि च इति, मनः प्राणेन्द्रियाणि इति। तेषां क्रियाः इत्युक्ते तेषां व्यापाराः, तेषां चेष्टाः इति। तेषां चेष्टाः योगेन अव्यभिचारिण्या योगेन धारयते। सा धृतिः हे पार्थ सात्विकी इति। यया बुद्धिया मनुष्यः किं मनसश्च कार्याणि, प्राणानां कार्याणि, एवमेव इन्द्रियाणां कार्याणि, चेष्टाः, सर्वान् अपि चेष्टाः सर्वाणि अपि किं
अव्यभिचारिण्या धृत्या धारयते। एवमेव योगेन योगेन अव्यभिचारिण्या धृत्या धारयते इति। अव्यभिचारिणी वृत्तिः इति। अव्यभिचारिणी इति शब्दः ज्ञातः खलु। भगवन् परमेशान भक्तिरव्यभिचारिणी इति गीता महात्म्य श्लोके वर्तते। अव्यभिचारिणी भक्तिः इति अत्र तत्र न अन्यत्र गच्छति इति। वि अभिचरति खलु। अभिचरति अर्थात् अन्यत्र गच्छति इति। एकस्मिन् मार्गे न गच्छति, एक गन्तव्ये मार्गे न गच्छति, परन्तु अन्यत्र गच्छति इति। अव्यभिचारिणी इत्युक्ते नियमितरूपेण एव गच्छति। नियतमार्गे एव निर्दिष्टमार्गे एव गच्छति इति अव्यभिचारिणी इति। न व्यभिचरति। एवं उद्दिष्टमार्गात् भ्रष्टः न भवति। निर्दिष्टमार्गात् भ्रष्टं बुद्धिः भ्रष्टा न भवति इति वक्तुं शक्नुमः। एवम् अव्यभिचारिण्या धृत्या। धृतिः इत्युक्ते डिटर्मिनेशन् खलु। डिटर्मिनेशन्, विल् पवर् इत्येवं फर्म्नेस् इत्यपि वक्तुं शक्नुमः। यया धारयते। धारयते इत्युक्ते नियन्त्रयति, कंट्रोल्स्, चेक्स् इति। धारयते धरति धारयति इति। णिचि खलु धरति, णिचि काजल् धारयति इति। धारयते इति आत्मनेपदी इति। धारयते इत्युक्ते कंट्रोल्स्, चेक्स्। किं तत्र नियन्त्रयति इत्येवं एवं स्थापयति। मधुसूदन सरस्वत्याः व्याख्यायाम् उन्मार्गात् निरुणद्धि इति ते लिखन्ति। निरुणद्धि, रुणद्धि इति वर्तते खलु। निरुणद्धि इति निरोधः इति वदामः खलु। निरुणद्धि उन्मार्गात् अर्थात् दुष्टमार्गात् निरुणद्धि इति। धृत्या यया धारयते मनः प्राणेन्द्रियक्रिया अर्थात् मानस वाचिक कायिक कर्माणि सर्वाण्यपि मनः मानसकर्माणि एवमेव वाचिककर्माणि प्राण शारीरकर्माणि इन्द्रियाणां कर्माणि। वाचिक इत्युक्ते सर्वेषाम् इन्द्रियाणां कर्माणि आगच्छन्ति इति। एवं सर्व इन्द्रियविषयाणाम् इन्द्रियाणां पृष्ठतः न धावन्ति इति। इन्द्रियाणां न विषयाणां पृष्ठतः। इन्द्रियाणि किं कुर्वन्ति? विषयाणां पृष्ठतः धावन्ति खलु। इन्द्रियाणि हयान् आहुः इति। यथा हयाः कुत्रचित् किमपि अपेक्षितं वस्तु वर्तते चेत् तत्र गच्छन्ति खलु। एवम् इन्द्रियाणि सर्वाणि धावन्ति। परन्तु अत्र उत्तमः साधकः सात्विकः साधकः तदा सः सम्यक् नियन्त्रणं करोति। अत एव मनः प्राणेन्द्रियक्रियाः अव्यभिचारिण्या धृत्या उद्दिष्टमार्गात् भ्रष्टा न भवति इयं धृतिः। एवमेव योगेन इत्युक्ते समाधिना इति। समाधि इति शङ्कराचार्याः समाधिना इति लिखन्ति। नित्यसमाध्यनुगतया धृत्या इति ते लिखन्ति। नित्यसमाध्यनुगतया। समाधिशब्दस्य अर्थः कः? मनः एकत्र एव स्थापितमिति। सम्यक् आधीयते मनः एकस्मिन् इति समाधिः खलु। अत्र कस्मिन् तत्र स्थापितमस्ति? कस्मिन् सम्यक् आधीयते मनः। कस्मिन् आधीयते इत्युक्ते ब्रह्मतत्त्वविषये। ब्रह्मतत्त्वविषये एव मनः तत्र स्थापितमस्ति। अत एव मनः सम्यक् समीचीनमार्गे एव तिष्ठति नित्यसमाध्यनुगतया। अत एव तत्र शङ्काविरहितं भवति। तत्र तस्य निश्चयः अपि सम्यक् भवति। यथा ज्ञानं सम्यक् भवति तदानीं निश्चयः अपि सम्यक् भवति। निश्चयः इत्युक्ते बुद्धिः निश्चयात्मिका वृत्तिः बुद्धिः खलु। तत्र बुद्धिः अपि निश्चयात्मिका भवति। सः निश्चयः अपि शङ्कारहितः भवति। समीचीनः निर्णयः भवति। समीचीनः निर्णयः यदा भवति तदानीम् अत्र कर्म अनुष्ठाने अपि शङ्का न भवति। धैर्येण अग्रे गच्छति। धैर्येण अव्यभिचारिण्या धृत्या अग्रे गच्छति इति। धृतिः अपि स्थिरा भवति। धृतिः अपि स्थिरा भवति। अव्यभिचारिणी भवति इति। तत्र योगेन अव्यभिचारिण्य
साधकः धृत्या धारयति इति ओके। धृतिः अपि अत्र स्थिरा भवति इति। इदानीं त्रयः श्लोकाः पठिताः। अनन्तरश्लोकः पठनीयः वा अग्रे पठिष्यामः। अस्माकं वीडियोस् अपि न आगताः खलु, एतावत्पर्यन्तं न आगताः इति कारणात् इदानीं अद्य त्रीन् श्लोकान् पठित्वा समापयामः। कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। प्रश्नाः न सन्ति आचार्य। अव्यभिचारिण्या धृत्या इत्यत्र किमपि अन्यत् वर्तते वा इति पश्यामि। मनः प्राणेन्द्रियक्रियाः धारणाशक्तिविषये एव यदा अस्माकं ज्ञानं समीचीनं भवति, ज्ञानमनुसृत्य एव अस्माकं निश्चयाः भवन्ति। कर्ता अपि एवमेव भवति, अस्माकं निश्चयः अपि समीचीनः भवति। यदा निश्चयः सम्यक् भवति, शङ्कारहितः भवति, तदानीम् अस्माकं धृतिः अपि डिटर्मिनेशन् अपि समीचीना एव भवति। तत्र कदापि भीतिं न अनुभवति। यदा रैट् डिसिशन् इति स्वीकृतमस्ति, तस्मिन् मार्गे गन्तुम् अस्माकं धैर्यमपि वर्तते। यत्र निश्चयः सम्यक् वर्तते तस्मिन् मार्गे गन्तुम् अस्माकं धैर्यमपि वर्तते। तदेव अत्र द्रष्टव्यमस्ति। धृतिः सा पार्थ सात्विकी इति। अग्रिमकक्षायाम् अनन्तरश्लोकान् पश्यामः। हरिः ओम् तत्सत्।